अथ अष्टमः ध्यानम्। ॐ अरुणाकरुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः रहमित्येव विभावये भवानीम्। ॐ ऋषिवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयिते स्वसुरेश्वरः ततः कोपबलाधीन चेताः शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतियुधायुधाः कम्बो नाम चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि 50 दशवाणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकालोहृदा मौर्या कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम एत्याज्ञाप्य सुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् तथा सिंहो महानादमतीव कृतवान् नृपः घण्टास्वनेन तन्नादमम्बिका चोपबृंहत धनुर्जा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैकाली जिज्ञे विस्तारितानना तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भायामरसिंहानामतिवीर्यबलान्विताः बहवोषौ विष्णूना तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनम् तद्वदेवी तच्छक्ते रसुरान्योमाययो हंसयुक्तविमानाग्रे साक्षसोत्रकमण्डलो आयाता ब्रह्मणशक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योधुमभ्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदासारं खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रते तनुं नारसिंहे नृसिंहस्य बिभ्रते सदृशं बभुः प्राप्ता तत्र सराक्षेपा क्षिप्तनखतत्रसंहते वज्रहस्ता तथैवेन्द्रे गजराजोपरिस्थितः प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिविदस्ताभिनिशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याः चण्डिकाम् ततो देवी शरीरात्तो विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा सतनिनादिनी
सा चाह धूम्रजटिल मेषानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवापतिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यर्जीवितुमिच्छथ बलाबले पादथ चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छन्तु लिप्यन्तो मच्छिवाभिषितेन यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुरा अमरशापूरिता जगमुर्यत्र कात्यायनी स्थिता ततः प्रथमवेवाग्रे शरशक्तिरिष्टिवृष्टिभिः भवर्षोर्धतामर्षास्तां देवीममरारय सा च तान् परितान् बाणान् शूलशक्ति परस्वधान् चिच्छेदलीलयाधमात धनुर्मुक्तैर्महेषुभिः तस्या विरतस्तथा काले शूलपातविदारिता खरवाङ्गोतितश्चारीन् कुर्वती विचरतरा कमण्डलुजलाक्षेप पहवीर्यान् हतौजसा ब्रह्माणि चाकरोषतो येन येन समधावति माहेश्वरीति शूलेन तथा चक्रेण वैष्णवीं दैत्यान् जघान कौमारी तथा शक्त्यातिकोपन ऐन्द्रीकुलशपातेन शतशो दैत्यदानवाः पेतुर्विदारिता पृथिव्यां मृतिरोगप्रवर्षिणः तुण्डप्रहारविध्वस्ता दृष्टाक्षदवश्यः वाराहमूर्त्यान्पतश्चक्रेण विदारिताः नखैर्विदारितश्चान्यान् भक्षयन्ति महासुरान् नारसिंहे च राजौ नादापूर्णदिगम्बरा चण्डाटहासैषुराः शिवदूत्याभिदूषिताः प्रेतो पृथिव्याम्बरितांश्तांश्चखादासायता इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वा विपायैर्विविहैर्नेसुरदेवारिसैनिकाः पलायनपरां दृष्ट्वा दैत्यान् मातृगणादितान् योद्धुमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युधेरपाणे इन्द्रशक्त्या महासुरः ततश्चन्द्रे स्ववज्रेण रक्तबीजमताडयत् कुलेन तस्यासु बहुशुस्रावशोणितम् समुत्तस्तुस्ततो योधास्तद्रूपास्तपराक्रमाः यावन्तः परितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तदवीर्यवविक्रमाः ते चाभियुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरुग्र शस्त्रपातादिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा भवाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैलं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रितमसुरेश्वराम् वैष्णवी चक्रभिन्नस्य रुधिरस्त्रावसम्भवे सहस्रशो जगद्व्याप्तं तत्प्रमाणे महासुरे सत्या जगान कौमारी वाराही च तथासिन माहेश्वरेति शूलेन रक्तबीजं महासुरं
स चापि गदया दैत्य सर्वा एवाहनग्वृथा मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्या हतस्य बहुधा शक्तिसुरादिभिर्भुवि पपातयो वै रक्तौ घस्तेन सञ्छतोऽसुराः तैश्चासुरासिक्सम्भूते सुरैः सकलं जगत् व्याप्तमासीत् ततो देव भयमाजगमुरुत्तमम् तान् विषणान् सुरान् दृष्ट्वा चण्डिका ब्राहसत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीक्षत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चरणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इति उक्त्वा तां ततो देवी शूलेनाभिजगानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिकाम् न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्या हतस्य देहात्तु बहुशुस्रावशोणितम् यतस्ततस्ततवक्त्रेण चामुण्डा सम्प्रतीक्षते मुखे समुद्गदायेस्य रक्तपातान् महासुराः तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिविश्रे जघान रक्तबीजं तं चामुण्डापि शोणितम् सपातमहे पृष्ठे शस्त्रशङ्खसमाहतः नीरसश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमुत मवापुस्ति दशानृपा तेषां मातृगणो जातो नरकाश्रीमदोद्धतः। जय जय श्री मार्कण्डेय पुराणे सावर्णिके मनमन्तरे देवी महात्म्यं परमस्तु सत्याः संसृजनमानस्य कामाः।